ओम श्री गणेशाय नमः। अथ श्री शुक्र स्तोत्र। नमस्ते भार्गव श्रेष्ठ देवदानव पूजिता वृष्टिरोधपकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवायानीपितस्तभ्यं वेद वेदांग पारगः परेण तपसा शुद्ध शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे। तारामंडल मध्यस्थ स्वभासां भासितांबरः। यस्योदये जगत्सर्वं मंगलाः भवेदिह। अस्तं याते हार्यष्टं यस्मात् तस्मै मंगलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रकीर्तितान् विद्याया जीवयक्षुक्रो नमस्ते भृगुनन्दना। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना। बलिराज्यप्रदो जीव तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गुरुवाण वन्दितं। जीवपुत्राय यो विद्या प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते करुणात्मने। सत्वराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रियमुत्तमां। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगातो मुच्यते रोगात् भयातो मुच्यते भयात्। यद्यत् प्रार्थयेत् वस्तु तत्त्ववाप्नोति सर्वदा। प्रातः काले प्रतक्तव्या भृगुपूजा प्रयत्ततः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधः। इति स्कंदपुराणे शुक्रस्तोत्रम्। ओम श्री गणेशाय नमः। अथ श्री शुक्रस्तोत्र। नमस्ते भार्गव श्रेष्ठ देवदानव पूजिता वृष्टिरोधपकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवायानीपितस्तभ्यं वेद वेदांग पारगः परेण तपसा शुद्ध शंकरो लोक शंकरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे। तारामंडल मध्यस्थ स्वभासां भासितांबरः।
यस्योदये जगत्सर्वं मंगलाः भवेदिह अस्तं याते हार्यष्टं यस्मात्तस्मै मंगलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रटीटितान् विद्याया जीवयक्षुक्रो नमस्ते भृगुनंदना ययाति गुरुवे तुभ्यं नमस्ते कविनंदना बलिराज्यप्रदो जीव तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वं गुरुवाण वंदितं जीवपुत्राय यो विद्या प्रदा तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते करुणात्मने सत्वराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलं पुत्रकामो लभेत् पुत्रान् स्त्रीकामो लभते श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगातो मुच्यते रोगात् भयातो मुच्यते भयात् यद्यत् प्रार्थयेत् वस्तु तत्त्ववाप्नोति सर्वदा प्रातः काले प्रतक्तव्या भृगुपूजा प्रयत्ततः सर्वपाप विनिर्मुक्तः प्राप्नुयात् शिवसन्निधः इति स्कंदपुराणे शुक्रस्तोत्रम्। ओम श्री गणेशाय नमः। अथ श्री शुक्रस्तोत्र। नमस्ते भार्गवश्रेष्ठ देवदानवपूजित वृष्टिरोधपकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवायानी पितस्तव्यं वेद वेदांगपारगः परेण तपसा शुद्ध शंकरो लोकशंकरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभासां भासिताम्बरः यस्योदये जगत्सर्वं मंगलाः भवेदिह अस्तं याते हार्यष्टं यस्मात्तस्मै मंगलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रटीटितान् विद्याया जीवयक्षुक्रो नमस्ते भृगुनंदना ययाति गुरुवे तुभ्यं नमस्ते कविनंदना बलिराज्यप्रदो जीव तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गुरुवाण वंदितं जीवपुत्राय यो विद्या प्रदा तस्मै नमो नमः।
नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते करुणात्मने सत्वराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् स्त्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रियमुत्तमाम् भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम् रोगातो मुच्यते रोगात् भयातो मुच्यते भयात् यद्यत् प्रार्थयेत् वस्तु तत्त्ववाप्नोति सर्वदा प्रातः काले प्रतक्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधः इति स्कंदपुराणे शुक्रस्तोत्रम्। ओम श्री गणेशाय नमः। अथ श्री शुक्रस्तोत्र। नमस्ते भार्गवश्रेष्ठ देवदानवपूजिता वृष्टिरोधपकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवायानीपितस्तभ्यं वेदांगपारगः परेण तपसा शुद्ध शंकरो लोकशंकरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभासां भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाः भवेदिह अस्तं याते हार्यष्टं यस्मात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रटीटितान् विद्याया जीवयक्षुक्रो नमस्ते भृगुनन्दना ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना बलिराज्यप्रदो जीव तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गुरुवाणवन्दितं जीवपुत्राय यो विद्या प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते करुणात्मने सत्वराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् स्त्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रियमुत्तमाम् भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम् रोगातो मुच्यते रोगात्
भयार्तो मुच्यते भयात् यद्यत् प्रार्थयेत् वस्तु तत्त्ववाप्नोति सर्वदा प्रातः काले प्रतक्तव्या भृगुपूजा प्रयत्ततः सर्वपाप विनिर्मुक्तः प्राप्नुयात् शिवसन्निधः इति स्कंद पुराणे शुक्रस्तोत्रम्। ओम श्री गणेशाय नमः। अथ श्री शुक्रस्तोत्र। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता वृष्टिरोधपकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवायानीपितस्तभ्यं वेद वेदांगपारगः परेण तपसा शुद्धा शंकरो लोकशंकरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभासां भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाः भवेदिह अस्तं याते हार्यष्टं यस्मात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रटीटितान् विद्याया जीवयक्षुक्रो नमस्ते भृगुनन्दना ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना बलिराज्यप्रदो जीव तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गुरुवाण वन्दितं जीवपुत्राय यो विद्या प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते करुणात्मने सत्वराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् स्त्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यम् स्त्रीकामः स्त्रियमुत्तमाम् भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम् रोगातो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयेत् वस्तु तत्त्ववाप्नोति सर्वदा प्रातः काले प्रतक्तव्या भृगुपूजा प्रयत्ततः सर्वपाप विनिर्मुक्तः प्राप्नुयात् शिवसन्निधः इति स्कंद पुराणे शुक्रस्तोत्रम्। ओम श्री गणेशाय नमः। अथ श्री शुक्रस्तोत्र। नमस्ते भार्गवश्रेष्ठ देवदानव पूजिता वृष्टिरोधपकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवायानीपितस्तभ्यं वेद वेदांगपारगः परेण तपसा शुद्धा
शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभासां भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाः भवेदिह अस्तं याते हार्यष्टं यस्मात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रटीटितान् विद्याया जीवयक्षुक्रो नमस्ते भृगुनन्दना ययाति गुरुवे तुभ्यं नमस्ते कविनन्दना बलिराज्यप्रदो जीव तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गुरुवाणवन्दितं जीवपुत्राय यो विद्या प्रदा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते करुणात्मने सत्वराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम् राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रियमुत्तमाम् भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम् रोगातो मुच्यते रोगात् भयातो मुच्यते भयात् यद्यत् प्रार्थयेत् वस्तु तत्त्ववाप्नोति सर्वदा प्रातः काले प्रतक्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधः इति स्कंदपुराणे शुक्रस्तोत्रम्।